राघवे नमः राघवा मावा यामि सांप यामि नमः गणान्त्वगणपतिगृं हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आ न शृण्वन्नोतिभिः सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च mm. हिरण्ययेन स वितारथेन देवो याति भुवन विपश्यन् अग्निन्दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रियतो यञ यज्ञियम् भागमेतुरायस्पोषाय जमानस्य सन्तु ओ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ओ आप्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भव अप्सु मे सोमो अब्रवेदन्तर्विश्वानि विश्वशम्भुवमापश्च विश्वभेषजीः गौरे मीमायसलीलानि एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदि बभूवुषी सहस्राक्षरपरमे व्योमन् ओ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः ओ अग्निर्मूर्ध्वादिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुंसि जिन्वती स्यो ना पृथिविभवा नृक्षरानिवेशनी यच्छ नः शर्म क्षेत्रस्य पतिना वयगुम् हिते नैव जयामसि गामश्वम् पोषयित्मासनो मृडातीदृशे ओ सहिताय अङ्गारकाय नमः ॐ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु च पुनः कृण्वगस्त्वा पितरम् युवानमन्वा तागुंस्येत्वयितम् तुमेतम् इदम् विष्णुर्विचक्रमेऽत्रेधानिदधे पदम् समूढमस्य पागुम् सुरे विष्णो रराटमसि ओः पृष्ठमसि स्थो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ओ बृहस्पते अतियदर्यो अर्हा अद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चवसर्त प्रजात तदस्मासुद्रविनन्ध्ये हि चित्रम् इन्द्रमरुत्व इह पाहि सो अपि बस्तु तस्य तव प्रणीति तव शूरशर्मन्ना विवासन्ति कवयः सु ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विशीमतः सुरुचो वेन आवह स उपमा अस्य विष्ठा सतश्च योनिमसतश्च निमसतश्च अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ॐ प्रवः शुक्राय भान्वे भरद्वम् हव्यम् मतिम् चाग्नये सुपूतम् यो दैर्व्यानि मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इन्द्राणी मासुनारिषु सुपत्नी महमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः इन्द्रम्बो विश्वदस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ओ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शयोरभिस्रवन्तु महा प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव जुगुमस्तन्नो अस्तु वयगृहस्य मपतयोरयेणा यमयमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आः कविशस्तावहन्ते न राजन् हविषमादयस्व अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ mm. कयानश्चित्र आभुवदूती सदा वृधः सखा mm. कया सचिष्ठया वृता आयङ्गौः प्रश्निरक्रमे दसनन्मातरम् पुनः mm. पितरम् च प्रयान्सुवः यत्ते देवे निरृतिरबबन्धदामग्रीवास्वविचत्यम् इदम् ते तद्विश्याम्यायुषोणमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ प्रत्यधिदेवता सहिताय राघवे नमः ेतुम् पेशो मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीनामृषिर्विप्राणाम् मयिषो मृगाणाम् श्येनो गृध्या नागस्वधितिर्वनानागुंसोमः पवित्रमत्येति रेभन्ने स चित्रचित्रञ्चितयन् तमस्मे चित्रक्षत्रचित्रतमम् मयोधा चन्द्रम् व्रयिम् पूर्वीरम् ब्रहन्तम् चन्द्रचन्द्राभिर्गृणते युवस्व mm. ओ अधिदेवताप्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः